श्रीगुरुभ्यो नमः। हरिः ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं लाकिन्यै नमः. ओं श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 6 अध्यायं 12 तीर्थक्षेत्र महिमै. ओं नमः चण्डिकायै. राजोवाच तीर्थानि भुवि पुण्यानि ब्रूहि मे मुनिं सत्तम गम्यानि मानवैर्देवैः क्षेत्राणि सरिस्तस्तथा बलं च यादृशं यत्र तीर्थेषु स्नानदानतः विधिं तु तीर्थयात्रायां नियमांश विशेषतः. व्यासोवाच शृणुराजन् प्रवक्ष्यामि तीर्थानि विविधानि च येषु तीर्थेषु देवीनां प्रशस्तान्यायनानि च नदीनां जाह्नवी श्रेष्ठा यमुना च सरस्वती नर्मदा गण्डकी सिन्धुः गोमती तमसा तथा. कावेरी चंद्रभागा च पुण्या वेत्रवती शुभा शर्मण्वती च सरयोः तापि च प्रमदिता तथा एतच्चगतिता राजन् अन्या च शतशः पुनः तासां समुद्रगा पुण्याः स्वल्पपुण्याः ह्यनप्रदिक्तिकाः समुद्रगानां ता पुण्याः सर्वे तौ गवहास्तु याः मासद्वयं श्रावणादाश्च सर्वा रजस्वलाः भवन्ति वृष्टियोगेन ग्राम्यवारिवः तथा पुष्करं च कुरुक्षेत्रं धर्मारण्यं शुभावनं प्रभासं च प्रयागं च नैमिषारण्य च मेव च विश्रुतं चार्बुधारण्यं विश्रुतस्तु सदा पुण्यः ख्यातो बद्रिकाश्रमः नरनारायणौ यत्र ते पातेतौ मुनीतपः वामनाश्रमाख्यातः शतयोपाश्रमस्तथा येन यत्र तपस्तप्तं तस्य नाम्नादिविश्रुतः. एवं पुण्यानि स्थानानि ह्यसंख्यातानि भूतले मुनिभिः परिगीतानि पावनानि महीपते. येषु स्थानेषु सर्वत्र देवी स्थानानि भूपते दर्शनात् पापहारिणी वसन्ति नियमेन च कथयिष्यामि तान् यग्रे प्रसंगेन च. कानिचित् तीर्थानि नृपदानानि व्रतानि च मकास्तथा तपांसि पुण्यकर्माणि सापेक्षाणि महीपते. द्रव्यशुद्धिं क्रियाशुद्धिं मनःशुद्धिम् अपेक्ष्य च पावनानि हि तीर्थानि तपांसि च व्रतानि च. कदाचित् द्रव्यशुद्धिः स्यात् क्रियाशुद्धि कदाचन दुर्लभ मनसशुद्धिः सर्वेषां सर्वदा नृप. मनस्तु संचलं राजन् अनेक विषयाश्रितं कथं शुद्धं भवेत् राजन् नानाभावसमाश्रितं कामक्रोधौ तथा लोभो ह्यङ्कारो मतस्तथा सर्वविघ्नकराहेते. तपतीर्थव्रतेषु च अहिंसा सत्यमस्तेयं शौचमिन्द्रियनिग्रहः स्वधर्मपालनं राजन् सर्वतीर्थफलप्रदं नित्यकर्म परित्यागान् मार्गे संसर्गदोषतः व्यर्थं तीर्थादिगमनं पापमेव अवशिष्यते. क्षालयन्ति हि तीर्थानि सर्वदा देहजं मलं मानसं क्षालितुं तानि न समर्थानि वै नृपशक्तानि यदि चेत्तानि. गङ्गातीरनिवासिनः मुनयोद्रोगसंयुक्ताः कथं स्युर्भावितेश्वराः वसिष्ठसदृशाः प्रह्वा विश्वामित्रादयः किल. रागद्वेषरता सर्वे कामक्रोधाकुला सदा चित्तशुद्धिमयं तीर्थं गङ्गातीप्योति पावनं यदि स्याद्दैव योगेन क्षालयत्यान्तरं मलं. विशेषेण तु सत्सङ्गो ज्ञाननिष्ठस्य भूपते न वेदा न च शास्त्राणि न व्रतानि तपांसि न नमका न च दानानि चित्तशुद्धेस्तु कारणं. वसिष्ठो ब्रह्मणपुत्रो वेदविद्याविशारदः रागद्वेषान्वितः कामं गङ्गातीरसमाश्रितः आटीबगं महायुद्धं विश्वामित्रवसिष्ठयोः जातं निरर्थकं द्वेषात् देवानां विस्मयप्रदं. विश्वामित्रो भगत्तत्र जातः परमतापसः शब्द स तु वसिष्ठेन हरिश्चन्द्रस्य कारणात्. कौशिकेन वसिष्ठोऽपि
त्वाठी देहपाकृतः शापादाडी भगौ जातौ तौ मुनि विशदप्रभौ निवासं प्रापतु स्थिरे शरसो मानसस्य च चक्रतुदारुणं युद्धं न कश्चञ्च प्रताडनैः वर्षाणामयुधं यावत् तावृषि रोषसंयुधौ युयुधाते मदोन्मत्तौ सिंहाविव परस्परं राजोवाच कथं तौ मुनिशार्दूलौ तापसौ धर्मतत्परौ परस्परं वैरपरौ सञ्जातौ केन हेतुना शापं परस्परं केन कारणेन महामते दत्तवन्तौ मितक्लेशकारकौ दुःखदौ नृणां व्यासोवाच हरिश्चन्द्रो नृपश्रेष्ठः त्रिशंघोतनयः पुरा बभुव रविवंशीयो रामचन्द्रस्य पूर्वजः अनपत्यत स राजर्षिः वरुणाय महाक्रतुं प्रतिजज्ञे पुत्रकामो नरमेदं दुरासतं वरुणस्तस्य सन्तुष्टो यज्ञस्य नियमे कृते ततार गर्भं राज्ञस्तु भार्या परमसुन्दरी राजा बभुव सन्तुष्टो दृष्ट्वा भार्यां सदोहतां चकार विधिवत् कर्म गर्भसंस्कारकारकं सुषुवे तनयं नारी सर्वलक्षणसंयुतं मुदं प्राप नृपस्तत्र पुत्रे जाते विशाम्पते कृतवान् जातकर्मादि संस्कार विधिमुत्तमं ततो हिरण्यं गोधोक्त्रीः ब्राह्मणेभ्यो विशेषतः जन्मोत्सवेति संवृद्धे के गेहे वैयाद साम्पतिः आजगाम महाराज विप्रवेशधरस्तथा पूजित पार्थिवेनाद तत्त्वा विधिवतासनं कार्ये पृष्ठे ब्रवीत् वाक्यं वरुणोऽस्मीति भूपतिम् कुरु यज्ञं सुतं कृत्वा पशुं परमपावनं सत्यवाग्भव राजेन्द्र संकल्पस्तु त्वया कृतः तच्छ्रुत्वा वचनं राजा विह्वलोऽतीव व्यताकुलः संस्तप्यादिं नृपप्राह वरुणं सत्कृताञ्जलिः स्वामिन् करोमि तं यज्ञं सर्वदा विधिपूर्वकं मया ते यत् प्रतिज्ञातं भवामि सत्यवागहं पूर्णे मासे विशुद्ध्येत धर्मपत्नी सुरोत्तम विशुद्धायां तु भार्यायां कर्तव्यशोर्मकः व्यासोवाच इत्युक्ते वचने राज्ञा वरुण स्वगृहं गतः राजा बभूव सन्तुष्टः किञ्चित् चिन्तातुरस्तथा पूर्णे मासि पुनः पाशी परीक्षार्थं नृपालये आजगाम द्विजो भूत्वा सुवेशशुष्टुपाशकः कृतार्हणं सुखासीनं भूपतिस्तं सुरोत्तमं उवाच विनयोपेतो हेतुगर्भं वचस्तथा असंस्कृतं सुतं स्वामिन् व्यूपे बध्नामि तं गतं संस्कृत्य क्षत्रियं कृत्वा यजेहं यज्ञमुत्तमं तयसे यदि देवत्वं ज्ञात्वा दीनं स्वसेवकम् असंस्कृतस्य बालस्य नाधिकारोति कुत्रचित् वरुणोवाच प्रतारयसि राजेन्द्र कृत्वा समयमग्रतः दुस्त्यजस्तव जानामि सुतस्नेहो ह्यपुत्रिणः गृहं व्रजामि भूपाल वचनात् तव कोमलात् कियत्कालं प्रतीक्षाः आगमिष्यामि ते गृहं भवितव्यं त्वया तात तथा सत्यवचोन्वितम् अन्यथा त्वयि मुञ्चामि कोपं शापसमन्वितम् राजोवाच समावर्त कर्मान्ते सर्वथा याद साम्पते कृत्वा पुत्रपशुं यज्ञे यजिष्ये विधिपूर्वकं व्यासोवाच तच्छ्रुत्वा वचनं राज्ञो वरुणप्रीतमानसः तथेत्युक्त्वा ययो पूर्णं नृपस्तु सुस्थितो भवति रोहिताख्य इति ख्यातः सुतस्तस्य विवृद्धिमान् यज्ञातश्चतुरः सर्व विद्यानां च विशारदः यज्ञस्य कारणं तेन ज्ञातं सर्वं सविस्तरं भयभीतस्ततः सोऽपि मत्वा मरणमात्मनः कृत्वा पलायनं वीरो गतोऽसौ गिरिः गह्वरे अकम्ये नृपतिस्थाने स्थितस्तत्र भयातुरः प्राप्ते काले तु वरुणो यज्ञार्थे नृपतेर्गृहं गत्वा तमाह भूपालं कुरु यज्ञं विशाम्पते प्रम्लानवदनो राजा तमाह व्यतितेन्द्रियः किं करोमि गत्त क्वापि सुतो मे सुरसत्तम श्रुत्वा तद्वचनं राज्ञः कुपितो यादसाम्पतिः शशाप तं नृपं कोपात् तत्सत्यवादिनं वृषं जालोदराभितो व्याधिः देहे भवतु ते नृप यत् प्रतारितश्चाहं कृत्वा कपटपण्डितः इति शब्दययोदाम स्वकं शरतस्तरस्तदा राजा चिन्तातुरस्तस्थौ भवने व्याधिपीडितः यदा दिव्यादितो राजा रोगेण शापजेनः तदा शास्त्रावपुत्रोऽपि पितरं व्याधिपीडितं पान्तिकप्राहपुत्रं हि पिता ते वृषदुःखितः जलोदरविकारेण शापजेन नृपात्
मज विनष्टं जीवितं तेद्यवृता जातस्य दुर्मते यत्यक्त्वा प्रपितरं दुःस्थं प्राप्तोऽस्मि गिरिकाह्वरं किमनेन शरीरेण प्राप्तं ते जन्मनः परं देहदं दुःखितं कृत्वा स्थितो यत्र सुदातमान् प्राणात्याज्यापितुः कार्ये सत्पुत्रेणेति निश्चयः त्वतर्थे दुःखितो राजा ग्रन्थति व्याधिपीडितः व्यासोवाच तथा कर्णवचस्तत्यं पान्तिकाद्धर्मसंयुतं यथा चक्रे मनोगन्तुं दृष्टुं तातं यथातुरं तथा विप्रवभुर्भूत्वा वासवस्तमुपागमत् रः प्राह हितं वाक्यं दयावानिव भारत। मूर्खोऽसि राजपुत्रत्वं गमनाय मतिं वृथा करोषि पितरं त्वद्य न जानासि व्यतायुतम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे हरिश्चन्द्रस्य जलोदरव्याधिपीठावर्णनं नाम द्वादशोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।